अथ त्रयस्त्रिंशोऽध्यायः। हरिः ओम्। अस्याजरासोदमामरित्रा अर्चद्धूमासो अग्नयः पावकाः श्वितीचयः श्वात्रासो भूरण्यवो वनरेखदो भायवो न सोमाः हरयो धूमकेतवो भातजूता उपद्यवी जतन्ते व्रेथगग्नयः जजानो मित्रा वरुणा जजा देवांरेतं बृहद अग्ने जक्षस्वन्दमम् जुक्ष्वाहि देवहूतमां अश्वां अग्नेरधीरिव निहोता पूर्व्यः सदः द्वेविरूपे चरतः स्वर्थे अन्यान्यावत्समुपधापयेते हरिरन्यस्यां भवति स्वधावान् शुक्रो अन्यस्यां ददृशे सुवर्चाः अयमिह प्रथमो धायि धात्रेभिरे होता ज्येष्ठो अध्वरे क्वीड्यः जमप्नवानो भृगवो विरुरुचुर्वने कुचित्रं विव्वं विषे विषे त्रीणि शतात्रिसहस्राण्यग्निन्त्रिगुश्च देवानवचा सपर्जन्न औक्षन् घृतैरस्त्रेणन् बर्हिरस्मा आदिद्धोतारण्यसादयन्त मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निम् कविगुसम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः अग्निर्भृत्राणि जङ्घनद्रवीणस्युर्विपन्यया समिद्धः शुक्र आहुतः विश्वेभिः सौम्यं मद्वग्न इन्द्रेण वायुना पिबामित्रस्य धामभिः आयदिखे नृपतिं तेज आनक्षुचिरेतो निखिक्तन्द्यौरभीके अग्निः शर्धमनवद्यञ्जुवानग्स्वाध्यञ्जनयत्सूदयच्च अग्ने शर्धमहते सौभगाय तवद्युम्नान्युत्तमानि सन्तो सञ्जास्पत्यग्गुसूयममा कृणुक्ष्वशत्रूयतामभितिष्ठामहाग्गुसि त्वाग्गुहि मन्द्रतममर्कशोकैर्भवरे महे महिनः श्रोक्ष्यग्ने इन्द्रन्नत्वा शवसा देवताभ्यायुं प्रणन्ति राधसा नृतमाः त्वे अग्ने स्वाहुतप्रिया सह सन्तु सूरयः जन्तारोजे मघवानो जनानामुर्भन्दयन्तगो नाम श्रुतिश्रुत्कर्णवह्निवृद्देवैरग्ने सयावभिः आसीदन्तु बर्हिः मित्रो अर्जमाप्रातर्जावाणो अध्वरम् विश्वेखामदितिर्जज्ञियानां विश्वेखामतिधृम्मानुखाणाम् अग्निर्देवानामव आवृणानः सुम्रेडीको भवतु जातवेदाः महो अग्नेः समिधानस्य शर्मण्यनागामित्रे वरुणे स्वस्तये श्रेष्ठे स्याम सवितुः सवीमनि तद्देवानामवो अद्यावृणीमहे आपश्चित्पिप्युस्तर्जो न गावो नक्षन्द्रितञ्जरितारस्त इन्द्र जाहि वायुर्न नियुतो नो अच्छात्वगुहि धीभृदयसे विवाजन्न गाव उपावतावतं मही जज्ञस्य रप्सुदा उभाकर्णा हिरण्ययां जदद्यसूर उदिते नागामित्रो अर्जमा सुवाति सविता भगः आसुते सिञ्चत श्रियगुरोदस्योरभिश्रियम् रसादधीतबृखभम् तं प्रत्नधायं भेनः तं प्रत्नधा पूर्वधा विश्वधेमधा ज्येष्ठदातिं बर्हिः खदग्स्वर्भिदम् प्रतीचीनं व्रजनन्दो हसे धुनिमा शुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्कृष्णिगर्भज्योतिर्जरायुरजसोऽभिमाने इममपाग्गुसङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति
आतिष्ठन्तं परिविश्वे अभूखं श्रियो वसानश्चरति स्वरोचिः महत्तद्वृष्णो असुरस्य नामा विश्वरूपो अमृतानि तस्थौ प्रवो महे मन्दमानायन्धसोर्चाविश्वानराय विश्वा भुवे इन्द्रस्य जस्य सुमखग्गु सहो महिश्रवो नृम्णञ्चरोदसी सप्रजदः बृहन्निदिध्म एकां भूरिशस्तं पृथुः स्वरुः जेखामिन्द्रो जुवासखाम् इन्द्रे हि मत्स्यन्दसो विश्वेभिः सोमपर्वभिः महां अभिष्टिरोजसाम् इन्द्रो वृत्रमवृणोच्छर्धनीतिः प्रमायिनाममिनाद्वर्पणीतिः अहन्व्यग्गु सामुषदग्वनेख्वा वृद्धेना अग्रेणोद्राम्याणम् कूतस्त्वमिन्द्रमाहिनः सन्ने कोजासि सत्पते किन्द इत्था सम्पृच्छसे समराणः शुभानैर्वोचैस्तन्नो हरिवोजत्ते अस्मे महां इन्द्रोज ओजसा कदाचन स्तरीरसि कदाचन प्रयुच्छसि महां इन्द्रोज ओजसा पर्जन्यो वृष्टिमां इव स्तोमैर्वत्सस्य भावृधे कदाचन स्तरीरसिनेन्द्रश्च सीदाशुखे उपोपेन्नु मघवन् भूय इन्नु तेदानन्देवस्य पृच्यते कदाचन प्रयुच्छसि उभे निपासि जन्मनि तुरीयादित्यसवनन्द इन्द्रियमातस्थावमृतं दिवि आतत्त इन्द्राय वः पनन्ता बिय ऊर्भङ्गो मन्तन्ति त्रित्सन्न सकृत्स्वञ्जे पुरुपुत्रां महीगुसहस्रधारां बृहतीन्दुदुक्षन्न इमान्ते धियं प्रभरे महो महीमस्य स्तोत्रे धिखणा जत्त आनजे तमुत्सवे च प्रसवे च सा सहिमिन्द्रं देवासः शवसा मदन्ननु बिभ्राड् बृहत् पिबतु सौम्यं मध्वायुर्दद्यज्ञपतावविहृतं वातजूतोजो अभिरक्षतित्मना प्रजाः पुपोख पुरुधाभिराजति उदुत्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकचक्षसा भुरण्यन्तं जनां अनु त्वं वरुण पश्यसि दैव्यावद्वर्जु आगतगुरथेन सूर्यत्वचा मध्वाजद्नग्गु समञ्जाधे तं रत्नधायं भेनश्चित्रं देवानां तं रत्नधा पूर्वधा विश्वधेमधा ज्येष्ठदातिं बरेहि खदग्गुस्वर्भिदम् प्रतीचीनं व्रजनन्दो हसे धुनिमा शुञ्जयन्तमनुया सुवर्धसे अयं भेनश्चोदयत्प्रश्निगर्भज्योतिर्जरायुरजसोऽभिमाने इममपाग्गुसङ्गमे सूर्यस्य शिशुन्न विभ्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः अप्रद्या वा पृथिवी अन्तरिक्षगु सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदधे सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सधानो विश्वं जगदभिपित्वे मनीखा जददियगच्छ वृत्रहन्नुदगा अभिसूर्ज सर्वं तदिन्द्रदेवशे ताराणिर्विश्वधरेशतो ज्योतिः क्रेदसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततग्गु सञ्जभार जदेदयुक्तहरितः सदस्तादाद्रात्रिव्यासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं गृणुतेद्यो रूपस्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ति
बन्महां असि सूर्यवडादित्यमहां असि मस्ते सतो महिमापनस्य तेद्धा देवमहां असि बट्सूर्यश्रवसा महां असि सत्रा देवमहां असि मन्ना देवानाम सृजः पुरोहितो विभुज्योतिरदाभ्यम् शरायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षद वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अद्या देवा उदिता सूर्यस्य निरगुहसः पिप्रेता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेना देवो जाति भुवनानि पश्यन् प्रवाव्रजे सुप्रया बर्हिरेखा मा विश्वतीव बीरिट इयाते विषामक्तोरुखसः पूर्वहूतौ वायुः पूखा स्वस्तये नियुत्वन्न इन्द्रवायु बृहस्पतिं मित्राग्निं पूषणं भगम् आदित्यान्मारुतं वरुणः प्राविता भुवन्मित्रो विश्वाभिरूतिभिः करतन्नः सुराधसः अधिन इन्द्रैखां विष्णो सजात्यानाम् इतामरुतो अश्विनां तं प्रत्नधायं भेनोजे देवास आन इडाभिर्विश्वेभिः सौम्यं मध्वो मासश्च रेखणी धृतः तं प्रत्नधा पूर्वधा विश्वधेमधा ज्येष्ठदातिं बरेहि खदगुस्वर्भिदम् प्रतीचीनं व्रजनन्दो हसे धुनिमा शुञ्जयन्तमनुया सुवर्धसे अयं भेनश्चोदयत्कृष्णिगर्भाज्योतिर्जरायुरजसोऽभिमाने इममपाग्गुसङ्गमे सूर्यस्य शिशुन्न विभ्रामतिभिरिहन्ति जे देवासो दिव्येकादशस्थ पृथिव्या मध्येकादशस्थ अप्सुक्षितो महिनैकादशस्थते देवासो जद्दमिमं जुषध्वम् आन इडाभिर्विदधे सुषस्तिर्विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सधानो विश्वं जगदभिपित्वे मनीखा विश्वेभिः सौम्यं मध्वग्न इन्द्रेण वायुना पिबामित्रस्य धामभिः ओमासश्च रेखणी धृतो विश्वे देवास आगत दाश्वाग्गुसोदाशुखः सुतम् अग्न इन्द्र वरुणमित्रदेवाः श्रद्धः प्रयन्तमारुतो तद्विष्णो उभाना सत्या रुद्रो अधग्नाः पूखा भगः सरस्वती जुखन्त इन्द्राग्निमित्रा वरुणादितिगुस्वाः पृथिवीन्द्यां मरुतः पर्वतां अपः हुवे विष्णुं पूषणं ब्रह्मणस्पतिं भगन्नुषग्गु सग्गु सवितारमूतये अस्मे रुद्रामे हना पर्वतासो व्रतरहत्ये बरहूतौ सजोखाः जहाशग्गु सतेस्तुवते धायि वज्र इन्द्र ज्येष्ठा अस्मां अवन्तु देवाः अर्वाञ्चो अद्या भवता जजत्रा आवो हर्दिभयमानो व्ययेयम् त्राध्वन्नो देवा निजुरो ब्रेकस्य त्राध्वं कर्तादवपदो जजत्राः विश्वे अद्य मरुतो विश्व ऊती विश्वे भवन्त्वग्नयः समिद्धाः विश्वे नो देवा अवसागमन्तु विश्वमस्तु द्रविणं भाजो अस्मे विश्वे देवाः शृणुते मग्गुहवं मे जे अन्तरिक्षे ज उपद्यविष्ठ जे अग्निजिह्वा उत वाजत्रा आसद्यास्मिन् बर्हिः किमादयध्वम् देवेभ्यो हि प्रथमं जज्ञियेभ्यो मृतत्वग्गुषु वसि भागमुत्तमम्
आदिद्दामानग्गु सवितर्व्युन्नुखे नूचीना जीवितामानुखेभ्यः प्रवायुमच्छा बृहतीमनीघा बृहद्रयिं विश्ववारग्गुरथप्राह्म द्युतद्यामानियुतः पत्यमानः कविः कविमियक्षसि प्रयज्यो इन्द्रवायु इमे सुता उपप्रयोभिरागतम् इन्दवो वामुषन्तिः मित्रगुहुवे पूतदक्षं वरुणं च ऋषादसम् धियङ्घ्रेताचिग्गुसाधन्ता तस्राजुवा कवः सुताना सत्यावृक्तबर्हिखः आयातग्गुरुद्रवर्तनी तं प्रत्नधायं वेनः तं प्रत्नधा पूर्वधा विश्वधेमधा ज्येष्ठदातिं बर्हिखदग्गुस्वर्भिदम् प्रतीचीनं व्रजनन्दो हसे धुनिमाशुञ्जयन्तमनुया सुवर्धसे अयं भेनश्चोदयत्प्रश्निगर्भज्योतिर्जरायुरजसोऽभिमाने इममपाग्गुसङ्गमे सूर्यस्य शिशुन्नभिभ्रामतिभिरिहन्ति विदद्यदि सरमारुग्णमुद्रिर्महिबाधः पूर्व्यग्गो सद्र्यक्कः अगरन्नयत्सुपद्यक्षराणामच्छारवं प्रथमा जानति गाद न हि स्पर्शमविदन्नन्यमस्माद्वैश्वानरात् पुर एतारमग्नेः एमे नमवृधन्नमृता अमृत्यं वैश्वानरं क्षैत्रजित्याय देवाः उग्राभिगणिनामृध इन्द्राग्नि हवामहे तानो मृडात ईदृशे उपास्मै गायतानरः पवमानायेन्दवे अभिदेवां इयक्षदे जेत्वा हि हत्ये मघवन्नवर्धन्ये शाम्बरे हरिवो जेगविष्टौ जेत्वा नूनमनुमदन्ति विप्राः पिबेन्द्रसोमग्गुसगणो मरुद्भिः जनिष्ठ उग्रः सहसेतुराय मन्द्र ओजिष्ठो बहुलाभिमानः अवर्धन्निन्द्रं मरुतश्चिदत्र माता जद्वीरन्ददनद्धनिष्ठा आतून इन्द्रभृत्रहन्नस्माकमर्दमा गहि महान्महीभिरुतिभिः त्वमिन्द्रप्रतूर्तिख्वभिविश्वा असि स्पृधः अशस्तिः जनिता विश्वतूरसि त्वन्तूर्जतरुख्यतः अनुते सुक्ष्मन्तुरयन्तमीयतुः क्षोणीशिशुन्नमातरा विश्वास्ते स्पृधः श्नथयन्तमन्यविवृत्रञ्जदिन्द्रतूर्भसि जद्नो देवानां प्रत्येति सुम्नमादित्यासो भवतां मृडयन्तः आवुर्भाची सुमतिर्भवृत्यादग्गुहोश्चिर्याभरिवो वित्तरा सत अदब्धेभिः सवितः पायुभिष्ट्वग्गु शिवेभिरद्य परिपाहिनो गयम् हिरण्यजिह्वः सुविताय नव्यसे रक्षामाकीर्णो अघशग्गु स ईशत प्रवीरया शुचयो दद्रिरेवा मध्वर्जुभिर्मधुमन्तः सुतासः बहव्वायो नियुतो जज्जच्छा पिबा सुतस्यन्दसो मदाय गाव उपावतावतं महीजद्दस्य रप्सुदा उभाकर्णा हिरण्यया काव्ययो राजाने कुक्रतवा दक्षस्य दूरोणे ऋषादसासदस्थ आ दैव्यावद्वर्जु आगतग्गुरधेन सूर्जत्वचा मध्वाजद्नग्गु समञ्जाथे तं प्रत्नधायं वेनः तं प्रत्नधा पूर्वधा विश्वधेमधा ज्येष्ठदातिं बर्हिखदग्गुस्वर्भिदम् प्रतीचीनं व्रजनन्दो हसे धुनिमाशुञ्जयन्तमनुया सुवर्धसे अयं भेनश्चोदयत्प्रश्निगर्भज्योतिर्जरायुरजसोऽभिमाने इममपाग्गुसङ्गमे सूर्यस्य शिशुन्नभिभ्रामतिभिरिहन्ति
तिरश्चीनो विततो रश्मिरेखामदः स्विदासीदुपरि स्विदासीत रेतोदा आसन्महिमान आसन् स्वदा अवस्तात् प्रयतिः परस्तात् आरोदसी अप्रेणदा स्वर्महज्जातञ्जदेनमपसो अधारयन् सो अध्वराय परिणीयते कविरत्यो नभ्भाजसात ये च नो हितः उक्थे बिर्भृत्रहन्तमाजा मन्दानाचिदा गिराम् आङ्गूखैराविवासदः उपनः सूनवो गिरः शृण्वन्त्वमृतस्य जे सुम्रेडीका भवन्तु नः ब्रह्माणि मे मतयः षड्गुसुतासः शुक्म ईयर्तिप्रभृतो मे अद्रिः आशासते प्रतिहर्जन्त्युक्थे माहरिवहतस्तानो अच्छ अनुत्तमा ते मगवन्न किर्नुनत्वा वां अस्ति देवताभ्यदानः न जायमानो न शते न जातो जानिकरिख्या गृणुहि प्रवृद्ध तदिदास भुवने कुज्येष्ठं जतो जद्न उग्रस्त्वेख नृम्णः सद्यो जद्नानो निरीणाति शत्रूननु यं विश्वे मदन्त्युमाः इमा उत्वा पुरुवसो गिरो वृधन्तु जामम पावकवर्णाः शुचयो विपश्चितो विस्तोमैरनुखत जस्यायं विश्व आर्जोदासः शेवधिपा अरिः तिरश्चिदर्जेरुषमेपवीरवितुभ्येत्सो अज्यते रयिः अयग्गुसहस्रं ऋषिभिः सहस्कृतः समुद्र इव पप्रथे सत्यः सो अस्य महिमा गृणेशवो जज्ञेखु विप्रराज्ये अदब्धेभिः सवितः पायुभिष्ट्वग्गु शिवेभिरद्य परिपाहिनो गयम् हिरण्यजिह्वः सुविदाय नव्यसे रक्षामा किर्नो अघषग्गु स ईशत आनो जद्नन्ति विस्पृशं वायो जाहि सुमन्मभिः अन्तः पवित्र उपरिश्रीणानो यग्गु शुक्रो अयामि ते इन्द्रवायु सुसन्दृशा सुहवे हहवामहे जधानः सर्व इज्जनो नमीवः संगमे सुमना असद रेधगित्था समृत्यः शशमे देवतातये जो नूनं मित्रावरुणावपिष्टय आचक्रे हव्यदातये आयातमुपभूखतं मध्वः पिबतमश्विना दुग्धं पयोवृषणाजिन्या वसुमानो मृधिष्ठमागतम् प्रयितु ब्रह्मणस्पतिः प्रदेव्येतु सूनृता अच्छाभिरन्नर्जं पङ्क्तिराधसन् देवा जद्दन्नयन्तु नः चन्द्रमा अप्स्वन्तरासु पर्णो धावते दिवि रयिं विषङ्गं बहुलं पुरस्पृहग्गु हरिरेति कनिक्रदत देवं देवं वो वसे देवं देवमभिष्टये देवं देवगुहुवेमभाजसात ये गृह्णन्तो देव्या धिया दिवि पृष्टो अरोचताग्निर्वैश्वानरो बृहन्न क्ष्मया वृधा न ओजसा च नो हितो ज्योतिखा बाधते तमः इन्द्राग्नि अपादीयं पूर्वागात् पद्वतीभ्यः हित्वी शिरो जिह्वयाब्बावदच्चरत्रिगुषत्पदान्यक्रमीत देवासो हिक्ष्मा मनवे समन्यवो विश्वे साकग्गुसरातयः तेनो अद्यते अपरन्तु चेतुनो भवन्तु वरिवो विदः अपाधमदभिषस्तिरशस्तिहाथेन्द्रोद्युम्न्या भवत देवास्त इन्द्रसख्या यजेमिरे बृहद्भानो मरुद्गण प्रभ इन्द्राय बृहते मरुतो ब्रह्मार्चत वृत्रगुहनदिवृत्रः शतक्रतुर्वज्रेण शतप्रभणा अस्येदिन्द्रो वावृधे वृष्ण्यग्गुशवो मदे सुतस्य विष्णवी
अद्यातमस्य महिमानमायवो नुष्टुभन्ति पूर्वधा इमा उक्त्वा जस्यायमयज्ञु सहस्रमूर्ध्व ऊखुणः इमा उक्त्वा पुरुवसो गिरो वर्धन्तु जामम पावकवर्णाः शुचयो विपश्चितो विस्तोमैरनुखद जस्यायं विश्व आर्जो दासः शेवधिपा अरिः तिरश्चिदर्जे रुषमे पवीरवितुभ्येत्सो अज्यते रैः अयज्ञु सहस्रं रेखिभिः सहस्कृतः समुद्र इव प्रधे सत्यः सो अस्य महिमा गृणेशवो जज्ञेखु विप्रराज्ये ऊर्ध्व ऊखुण ऊतये तिष्ठा देवो न सविता ऊर्ध्वभाजस्य सनिता जदञ्जिभिर्भगद्भिर्भयामहे हरिः ॐ जज्जाग्रतः।